गङ्गाकवचस्य विष्णुरिषिविराट् छन्दः चतुर्दश पुरुष उद्धारणार्थे पाठे विनियोगः। ॐ द्रव्यरूपा महाभागा स्नाने च तर्पणेऽपि च अभिषेके पूजने च पातु मां शुक्लरूपिणी। विष्णुपादप्रसूतासि वैष्णवी नामधारिणी पाहि मां सर्वतो रक्षेत् गंगा त्रिपथगामिनी। मन्दाकिनी सदा पातु देहान्ते स्वर्गवल्लभा अलकनन्दा च वामभागे पृथिव्यां यातु तिष्ठति। भोगवती च पाताले स्वर्गे मन्दाकिनी तथा पञ्चाक्षरमिमं मन्त्रं यः पठेत् शृणुयादपि रोगी रोगात् प्रमुच्येत् बद्धो मुच्येत बन्धनात्। गुर्विणी जनयेत् पुत्रं वन्ध्या पुत्रवती भवेत्। गङ्गास्मरणमात्रेण निष्पापो जायते नरः यः पठेत् गृहमध्ये तु गंगा स्नानफलं लभेत्। स्नानकाले पठेद्यस्तु शतकोटिफलं लभेत्। यः पठेत् प्रयतो भक्त्या मुक्तः कोटिकुलैः सह। ॐ गंगायै नमः। गङ्गाकवचस्य विष्णुरिषिविराट् छन्दः चतुर्दश पुरुष उद्धारणार्थे पाठे विनियोगः। ॐ द्रव्यरूपा महाभागा स्नाने च तर्पणेऽपि च अभिषेके पूजने च पातु मां शुक्लरूपिणी। विष्णुपादप्रसूतासि वैष्णवी नामधारिणी पाहि मां सर्वतो रक्षेत् गंगा त्रिपथगामिनी। मन्दाकिनी सदा पातु देहान्ते स्वर्गवल्लभा अलकनन्दा च वामभागे पृथिव्यां यातु तिष्ठति। भोगवती च पाताले स्वर्गे मन्दाकिनी तथा पञ्चाक्षरमिमं मन्त्रं यः पठेत् शृणुयादपि रोगी रोगात् प्रमुच्येत् बद्धो मुच्येत बन्धनात्। गुर्विणी जनयेत् पुत्रं वन्ध्या पुत्रवती भवेत्। गङ्गास्मरणमात्रेण निष्पापो जायते नरः यः पठेत् गृहमध्ये तु गंगा स्नानफलं लभेत्। स्नानकाले पठेद्यस्तु शतकोटिफलं लभेत्। यः पठेत् प्रयतो भक्त्या मुक्तः कोटिकुलैः सह। ॐ गङ्गायै नमः। गङ्गाकवचस्य विष्णुरिषिविराट् छन्दः चतुर्दश पुरुष उद्धारणार्थे पाठे विनियोगः।
द्रव्यरूपा महाभागा स्नाने च तर्पणेऽपि च अभिषेके पूजने च पातु मां शुक्लरूपिणी विष्णुपादप्रसूतासि वैष्णवी नामधारिणी पाहि मां सर्वतो रक्षेद्गङ्गा त्रिपथगामिनी मन्दाकिनी सदा पातु देहान्ते स्वर्गवल्लभा अलकनन्दा च वामभागे पृथिव्यां यातु तिष्ठति भोगवती च पाताले स्वर्गे मन्दाकिनी तथा पञ्चाक्षरमिमं मन्त्रं यः पठेत् शृणुयादपि रोगी रोगात् प्रमुच्येत् बद्धो मुच्येत बन्धनात् गुर्विणी जनयेत् पुत्रं वन्ध्या पुत्रवती भवेत् गङ्गा स्मरणमात्रेण निष्पापो जायते नरः यः पठेत् गृहमध्ये तु गङ्गा स्नानफलं लभेत् स्नानकाले पठेद्यस्तु शतकोटिफलं लभेत् यः पठेत् प्रयतो भक्त्या मुक्ता कोटिकुलैः सह ॐ गङ्गायै नमः गङ्गाकवचस्य विष्णुऋषिविराट् छन्दः चतुर्दश पुरुष उद्धारणार्थे पाठे विनियोगः ॐ द्रव्यरूपा महाभागा स्नाने च तर्पणेऽपि च अभिषेके पूजने च पातु मां शुक्लरूपिणी विष्णुपादप्रसूतासि वैष्णवी नामधारिणी पाहि मां सर्वतो रक्षेद्गङ्गा त्रिपथगामिनी मन्दाकिनी सदा पातु देहान्ते स्वर्गवल्लभा अलकनन्दा च वामभागे पृथिव्यां यातु तिष्ठति भोगवती च पाताले स्वर्गे मन्दाकिनी तथा पञ्चाक्षरमिमं मन्त्रं यः पठेत् शृणुयादपि रोगी रोगात् प्रमुच्येत् बद्धो मुच्येत बन्धनात् गुर्विणी जनयेत् पुत्रं वन्ध्या पुत्रवती भवेत् गङ्गा स्मरणमात्रेण निष्पापो जायते नरः यः पठेत् गृहमध्ये तु गङ्गा स्नानफलं लभेत् स्नानकाले पठेद्यस्तु शतकोटिफलं लभेत् यः पठेत् प्रयतो भक्त्या मुक्ता कोटिकुलैः सह ॐ गङ्गायै नमः गङ्गाकवचस्य विष्णुऋषिविराट् छन्दः चतुर्दश पुरुष उद्धारणार्थे पाठे विनियोगः ॐ द्रव्यरूपा महाभागा स्नाने च तर्पणेऽपि च अभिषेके पूजने च पातु मां शुक्लरूपिणी
विष्णुपाद प्रसूतासि वैष्णवी नामधारिणी पाहि मां सर्वतो रक्षेत् गंगा त्रिपथगामिनी मंदाकिनी सदा पातु देहान्ते स्वर्गवल्लभा अलकनन्दा च वामभागे पृथिव्यां यातु तिष्ठति भोगवती च पाताले स्वर्गे मन्दाकिनी तथा पञ्चाक्षरमिमं मन्त्रं यः पठेत् शृणुयादपि रोगी रोगात् प्रमुच्येत् बद्धो मुच्येत बन्धनात् गुर्विणी जनयेत् पुत्रं वन्ध्या पुत्रवती भवेत् गंगा स्मरणमात्रेण निष्पापो जायते नरः यः पठेत् गृहमध्ये तु गंगा स्नानफलं लभेत् स्नानकाले पठेद्यस्तु शतकोटिफलं लभेत् यः पठेत् प्रयतो भक्त्या मुक्तः कोटिकुलैः सह। ॐ गंगायै नमः। गंगाकवचस्य विष्णुऋषिविराट् छन्दः चतुर्दश पुरुष उद्धारणार्थे पाठे विनियोगः। ॐ द्रव्यरूपा महाभागा स्नाने च तर्पणेऽपि च अभिषेके पूजने च पातु मां शुक्लरूपिणी विष्णुपाद प्रसूतासि वैष्णवी नामधारिणी पाहि मां सर्वतो रक्षेत् गंगा त्रिपथगामिनी मंदाकिनी सदा पातु देहान्ते स्वर्गवल्लभा अलकनन्दा च वामभागे पृथिव्यां यातु तिष्ठति भोगवती च पाताले स्वर्गे मन्दाकिनी तथा पञ्चाक्षरमिमं मन्त्रं यः पठेत् शृणुयादपि रोगी रोगात् प्रमुच्येत् बद्धो मुच्येत बन्धनात् गुर्विणी जनयेत् पुत्रं वन्ध्या पुत्रवती भवेत् गंगा स्मरणमात्रेण निष्पापो जायते नरः यः पठेत् गृहमध्ये तु गंगा स्नानफलं लभेत् स्नानकाले पठेद्यस्तु शतकोटिफलं लभेत् यः पठेत् प्रयतो भक्त्या मुक्तः कोटिकुलैः सह। ॐ गंगायै नमः। गंगाकवचस्य विष्णुऋषिविराट् छन्दः चतुर्दश पुरुष उद्धारणार्थे पाठे विनियोगः। ॐ द्रव्यरूपा महाभागा स्नाने च तर्पणेऽपि च अभिषेके पूजने च पातु मां शुक्लरूपिणी विष्णुपाद प्रसूतासि वैष्णवी नामधारिणी पाहि मां सर्वतो रक्षेत् गंगा त्रिपथगामिनी
मन्दाकिनी सदा पातु देहान्ते स्वर्गवल्लभा अलकनन्दा च वामभागे पृथिव्यां यातु तिष्ठति भोगवती च पाताले स्वर्गे मन्दाकिनी तथा पञ्चाक्षरमिमं मन्त्रं यः पठेत् शृणुयादपि रोगी रोगात् प्रमुच्येत् बद्धो मुच्येत बन्धनात् गुर्विणी जनयेत् पुत्रं वन्ध्या पुत्रवती भवेत् गंगा स्मरणमात्रेण निष्पापो जायते नरः यः पठेत् गृहमध्ये तु गंगा स्नानफलं लभेत् स्नानकाले पठेद्यस्तु शतकोटिफलं लभेत् यः पठेत् प्रयतो भक्त्या मुक्तः कोटिकुलैः सह। ॐ गंगायै नमः। गंगाकवचस्य विष्णुऋषिविराट् छन्दः चतुर्दश पुरुष उद्धारणार्थे पाठे विनियोगः। ॐ द्रव्यरूपा महाभागा स्नाने च तर्पणेऽपि च अभिषेके पूजने च पातु मां शुक्लरूपिणी विष्णुपादप्रसूतासि वैष्णवी नामधारिणी पाहि मां सर्वतो रक्षेत् गंगा त्रिपथगामिनी मन्दाकिनी सदा पातु देहान्ते स्वर्गवल्लभा अलकनन्दा च वामभागे पृथिव्यां यातु तिष्ठति भोगवती च पाताले स्वर्गे मन्दाकिनी तथा पञ्चाक्षरमिमं मन्त्रं यः पठेत् शृणुयादपि रोगी रोगात् प्रमुच्येत् बद्धो मुच्येत बन्धनात् गुर्विणी जनयेत् पुत्रं वन्ध्या पुत्रवती भवेत् गंगा स्मरणमात्रेण निष्पापो जायते नरः यः पठेत् गृहमध्ये तु गंगा स्नानफलं लभेत् स्नानकाले पठेद्यस्तु शतकोटिफलं लभेत् यः पठेत् प्रयतो भक्त्या मुक्तः कोटिकुलैः सह। ॐ गंगायै नमः। गंगाकवचस्य विष्णुऋषिविराट् छन्दः चतुर्दश पुरुष उद्धारणार्थे पाठे विनियोगः। ॐ द्रव्यरूपा महाभागा स्नाने च तर्पणेऽपि च अभिषेके पूजने च पातु मां शुक्लरूपिणी विष्णुपादप्रसूतासि वैष्णवी नामधारिणी पाहि मां सर्वतो रक्षेत् गंगा त्रिपथगामिनी मन्दाकिनी सदा पातु देहान्ते स्वर्गवल्लभा अलकनन्दा च वामभागे पृथिव्यां यातु तिष्ठति
भोगवती च पाताले स्वर्गे मन्दाकिनी तथा पञ्चाक्षरमिमं मन्त्रं यः पठेत् शृणुयादपि रोगी रोगात् प्रमुच्येत् बद्धो मुच्येत बन्धनात् गुर्विणी जनयेत् पुत्रं वन्ध्या पुत्रवती भवेत् गङ्गास्मरणमात्रेण निष्पापो जायते नरः यः पठेत् गृहमध्ये तु गङ्गास्नानफलं लभेत् स्नानकाले पठेद्यस्तु शतकोटिफलं लभेत् यः पठेत् प्रयतो भक्त्या मुक्तः कोटिकुलैः सह ॐ गङ्गायै नमः गङ्गाकवचस्य विष्णुऋषिविराट्छन्दः चतुर्दश पुरुष उद्धारणार्थे पाठे विनियोगः ॐ द्रव्यरूपा महाभागा स्नाने च तर्पणेऽपि च अभिषेके पूजने च पातु मां शुक्लरूपिणी विष्णुपादप्रसूतासि वैष्णवी नामधारिणी पाहि मां सर्वतो रक्षेत् गङ्गा त्रिपथगामिनी मन्दाकिनी सदा पातु देहान्ते स्वर्गवल्लभा अलकनन्दा च वामभागे पृथिव्यां यातु तिष्ठति भोगवती च पाताले स्वर्गे मन्दाकिनी तथा पञ्चाक्षरमिमं मन्त्रं यः पठेत् शृणुयादपि रोगी रोगात् प्रमुच्येत् बद्धो मुच्येत बन्धनात् गुर्विणी जनयेत् पुत्रं वन्ध्या पुत्रवती भवेत् गङ्गास्मरणमात्रेण निष्पापो जायते नरः यः पठेत् गृहमध्ये तु गङ्गास्नानफलं लभेत् स्नानकाले पठेद्यस्तु शतकोटिफलं लभेत् यः पठेत् प्रयतो भक्त्या मुक्तः कोटिकुलैः ॐ गङ्गायै नमः गङ्गाकवचस्य विष्णुऋषिविराट्छन्दः चतुर्दश पुरुष उद्धारणार्थे पाठे विनियोगः ॐ द्रव्यरूपा महाभागा स्नाने च तर्पणेऽपि च अभिषेके पूजने च पातु मां शुक्लरूपिणी विष्णुपादप्रसूतासि वैष्णवी नामधारिणी पाहि मां सर्वतो रक्षेत् गङ्गा त्रिपथगामिनी मन्दाकिनी सदा पातु देहान्ते स्वर्गवल्लभा अलकनन्दा च वामभागे पृथिव्यां यातु तिष्ठति भोगवती च पाताले स्वर्गे मन्दाकिनी तथा पञ्चाक्षरमिमं मन्त्रं यः पठेत् शृणुयादपि
रोगी रोगात् प्रमुच्येत् बद्धो मुच्येत बन्धनात् गुर्विणी जनयेत् पुत्रं वन्ध्या पुत्रवती भवेत् गङ्गास्मरणमात्रेण निष्पापो जायते नरः यः पठेत् गृहमध्ये तु गङ्गास्नानफलं लभेत् स्नानकाले पठेद्यस्तु शतकोटिफलं लभेत् यः पठेत् प्रयतो भक्त्या मुक्तः कोटिकुलैः ॐ गङ्गायै नमः। गङ्गाकवचस्य विष्णुऋषिविराट् छन्दः चतुर्दश पुरुष उद्धारणार्थे पाठे विनियोगः ॐ द्रव्यरूपा महाभागा स्नाने च तर्पणेऽपि च अभिषेके पूजने च पातु मां शुक्लरूपिणी विष्णुपादप्रसूतासि वैष्णवी नामधारिणी पाहि मां सर्वतो रक्षेत् गङ्गा त्रिपथगामिनी मन्दाकिनी सदा पातु देहान्ते स्वर्गवल्लभा अलकनन्दा च वामभागे पृथिव्यां यातु तिष्ठति भोगवती च पाताले स्वर्गे मन्दाकिनी तथा पञ्चाक्षरमिमं मन्त्रं यः पठेत् शृणुयादपि रोगी रोगात् प्रमुच्येत् बद्धो मुच्येत बन्धनात् गुर्विणी जनयेत् पुत्रं वन्ध्या पुत्रवती भवेत् गङ्गास्मरणमात्रेण निष्पापो जायते नरः यः पठेत् गृहमध्ये तु गङ्गास्नानफलं लभेत् स्नानकाले पठेद्यस्तु शतकोटिफलं लभेत् यः पठेत् प्रयतो भक्त्या मुक्तः कोटिकुलैः ॐ गङ्गायै नमः। गङ्गाकवचस्य विष्णुऋषिविराट् छन्दः चतुर्दश पुरुष उद्धारणार्थे पाठे विनियोगः ॐ द्रव्यरूपा महाभागा स्नाने च तर्पणेऽपि च अभिषेके पूजने च पातु मां शुक्लरूपिणी विष्णुपादप्रसूतासि वैष्णवी नामधारिणी पाहि मां सर्वतो रक्षेत् गङ्गा त्रिपथगामिनी मन्दाकिनी सदा पातु देहान्ते स्वर्गवल्लभा अलकनन्दा च वामभागे पृथिव्यां यातु तिष्ठति भोगवती च पाताले स्वर्गे मन्दाकिनी तथा पञ्चाक्षरमिमं मन्त्रं यः पठेत् शृणुयादपि रोगी रोगात् प्रमुच्येत् बद्धो मुच्येत बन्धनात् गुर्विणी जनयेत् पुत्रं वन्ध्या पुत्रवती भवेत् गङ्गा
स्मरणमात्रेण निष्पापो जायते नरः यः पठेत् गृहमध्ये तु गङ्गा स्नानफलं लभेत् स्नानकाले पठेद्यस्तु शतकोटिफलं लभेत् यः पठेत् प्रयतो भक्त्या मुक्तः कोटिकुलैः सह। ॐ गङ्गायै नमः। गङ्गाकवचस्य विष्णुऋषिविराट् छन्दः 14 पुरुष उद्धारणार्थे पाठे विनियोगः। ॐ द्रव्यरूपा महाभागा स्नाने च तर्पणेऽपि च अभिषेके पूजने च पातु मां शुक्लरूपिणी। विष्णुपादप्रसूतासि वैष्णवी नामधारिणी पाहि मां सर्वतो रक्षेत् गङ्गा त्रिपथगामिनी। मन्दाकिनी सदा पातु देहान्ते स्वर्गवल्लभा अलकनन्दा च वामभागे पृथिव्यां यातु तिष्ठति। भोगवती च पाताले स्वर्गे मन्दाकिनी तथा पञ्चाक्षरमिमं मन्त्रं यः पठेत् शृणुयादपि रोगी रोगात् प्रमुच्येत् बद्धो मुच्येत बन्धनात्। गुर्विणी जनयेत् पुत्रं वन्ध्या पुत्रवती भवेत्। गङ्गा स्मरणमात्रेण निष्पापो जायते नरः यः पठेत् गृहमध्ये तु गङ्गा स्नानफलं लभेत् स्नानकाले पठेद्यस्तु शतकोटिफलं लभेत् यः पठेत् प्रयतो भक्त्या मुक्तः कोटिकुलैः सह।